महामाया महालक्ष्मी महावाणी महेश्वरी महादेवी महारात्रि महिषासुरमद्दिनी कालरात्रिकुः पूर्णा नन्दाद्या भद्रिकानिशा जया रिक्ता महाशक्ति देवमादा कृशोदरी शचीन्द्राणी शक्रनुदा शङ्करप्रियवल्लभा मखावरागजननी मदनोन्मदिनी मही वैकुण्डनाथरमणि विष्णुवक्षस्थलस्थिदा विश्वेश्वरी विश्वमादा वरदा भयदा शिवा शूरिनी चक्रिणी मा च पाशिनी शङ्खधारिणी गदिनीमुण्ढमाला च कमला करुणालया पद्माक्षधारिणी ह्यम्बा महाविष्णुप्रियं करी गोलो गनाधरमणि गोलोकेश्वर पूजिता गया गङ्गा च यमुना गोमदी गरुडासना गण्डकीसरयुस्ताबी देवा चैव पयस्विनी नर्मदा चैव कावेरी केदारस्थलवासिनी किशोरी केशवनुदा महेन्द्रपरिवन्दिता ब्रह्मादिदेवनिर्माणकारिणी देवपूजिता कोडिब्रह्माण्डमध्यस्था कोटिब्रह्माण्डकारिणी श्रुतिरूपा श्रुतिकरी जननी लोकमादृका त्रिलोकजननी तन्त्रमन्त्रस्वरूपिणी तरुणी च तमोहन् मङ्गला मङ्गलायन मधुकैडभमधनी शुम्भासुरविनाशिनी निशुम्बादिहरामादा, हरिशङ्करपूजिता सर्वदेवमयी सर्वा शरणागदपालिनी शरण्या शम्भुवनिदा सिन्धुतीरनिवासिनी गन्धर्वगानरसिका गीता गोविन्दवल्लभा त्रैलोक्यपालिनी तत्त्वरूपातारुण्य पूरिदा चन्द्रावली चन्द्रमुखी चन्द्रिका चन्द्रपूजिता चन्द्रा शशाङ्कभगिनी गीतवाद्यपरायणा सृष्टिरूपा सृष्टिकरी सृष्टिसंहारकारिणी इति ते कदिदं लक्ष्म्या नाम्नामष्टोत्तरं शतं त्रिसन्ध्यं प्रयदो भूत्वा पडयदेत्तत्समाहिद यं यं कामयदे कामं तं तं प्राप्नोत्यसंशय